सर्वशक्ति यावच्छक्ति ध्यान आवाहनादि ध्यान आवाहनादि षोडश उपचार षोडशोपचार पूजा आराधना पूजा आराधना। कुण्डलाय कामप्रदसुरधर्षलात्मने नमः। चक्रमुद्राय रक्षा। सरस्वतीमृतिकोर्त्य आरक्षमर्त्यातीर्थं कलशोदकेन किञ्चनकेभ्य भोजोपकरणं प्रोच्य देवस्य मूर्तिनिति प्रोच्य आत्मानं प्रोच्य शङ्खमद्दन्तं तोयं प्राणितश्चेतोपरि मङ्गलक्रमरोह्य। परमात्मा व्यवस्थितः स ब्रह्म शिवस्येन्द्रसोच्चर परमस्वराय ॐ चन्द्राय नमः, रुद्राय नमः, ॐ पश्चिमद्वारे द्वारश्री नमः, ॐ जयाय नमः, विजयाय नमः, ॐ उत्तरद्वारे द्वारश्री नमः, ॐ शङ्खनिधये नमः, पुष्पनिधये। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। त्रिशां सदाशिवाय नमः। आवाहयामि।